ఫ్రెండ్స్ అందరికీ నమస్కారం వెల్కమ్ టు మై ఛానల్ ఈరోజు ఒక చిన్న వీడియో క్లిప్ అండి మన తెలంగాణలోని కాళేశ్వరంలోని సరస్వతి పుష్కరాలు జరుగుతున్నాయి కదా అక్కడికైతే మేమైతే ఫ్యామిలీతో సహా వెళ్ళామండి అక్కడ ఏ విధంగా అన్ని సెట్ చేశారో జనాలు ఎంతమంది ఉన్నారో ఈ చిన్న వీడియోలో చూడండి ఓం శ్రీం రమా ॐ श्रीं भगवत्यै नमः ॐ श्रीं चारुवीणाधराय नमः ॐ श्रीं सुभायै नमः ॐ श्रीं गायत्र्यै नमः ॐ श्रीं शाङ्कर्यै नमः ॐ श्रीं शुद्धायै नमः ॐ श्रीं मुनिबृन्दनिसेवितायै नमः ॐ श्रीं सम्पत्कर्यै नमः ॐ श्रीं सुधायै नमः ॐ श्रीं साध्यै नमः ॐ श्रीं सर्वकारणरूपिण्यै नमः ॐ श्रीं यज्ञप्रियायै नमः ॐ श्रीं वेदमात्रे नमः ॐ श्रीं सुरासुरगणार्चिताय नमः ॐ श्रीं परमाणवे नमः ॐ श्रीं निराकारायै नमः ॐ श्रीं निरञ्जनायै नमः ॐ श्रीं संवितृपायै नमः ॐ श्रीं विश्वमय्यै नमः ॐ श्रीं विश्वानन्दविवर्धिन्यै नमः ॐ श्रीं योगीश्वर्यै नमः ॐ श्रीं योगमायायै नमः योगरूपायै नमः ॐ श्रीं अविकारिण्यै नमः ॐ श्रीं निर्गुणायै नमः ॐ श्रीं निष्क्रियायै नमः ॐ श्रीं शान्तायै नमः ॐ श्रीं निष्कलायै नमः ॐ श्रीं द्वैतवर्जितायै नमः ॐ श्रीं निराश्रयायै नमः ॐ श्रीं निराधारायै नमः ॐ श्रीं नामरूपविवर्जितायै नमः ॐ श्रीं अप्रमेयायै नमः ॐ श्रीं स्वप्रकाशायै नमः ॐ श्रीं कूटस्थायै नमः ॐ श्रीं निखिलेश्वर्यै नमः ॐ श्रीं नित्यायै नमः ॐ श्रीं अव्ययायै नमः ॐ श्रीं नित्यमुक्ताय नमः ओम श्री निर्विकल्पाय नमः ओम श्री भवापहाय नमः ओम श्री सावित्री नमः ओम श्री निर्मलाय नमः ओम श्री सूक्ष्माय नमः ओम श्री विश्वब्रह्म